हरि ओम्। नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः सप्तमं दिनं। गतकक्षायां वयं लघुसिद्धान्तकौमुद्याः आरम्भं कृतवन्तः। तत्र मङ्गलाचरणं दृष्टवन्तः, नत्वा सरस्वतीम् इति। तथैव तत्र कानि प्रकरणानि लघुसिद्धान्तकौमुद्यां सन्ति इति दृष्टवन्तः। तत्र चतुर्णां प्रकरणानामेव अत्र अध्ययनं भवति इत्यपि ज्ञातवन्तः। तानि तु संज्ञाप्रकरणं, अच्सन्धिप्रकरणं, हल्सन्धिप्रकरणं, विसर्गसन्धिप्रकरणम्, एवं चतुर्णामेव अत्र अध्ययनं भवति इति ज्ञातम्। अनन्तरं माहेश्वरसूत्राणि अपि वयं दृष्टवन्तः। तत्र 14 सूत्राणि सन्ति इति ज्ञातवन्तः। अत्र माहेश्वरसूत्राणि इति चेत् तत्र वर्णानामेव एकस्मिन् क्रमे वर्णानामेव बोधनमेव अत्र माहेश्वरसूत्रेषु भवति इति ज्ञातव्यम्। अत्र आ इ उ ऋ लृ ए ओ ऐ औ इत्यादि वर्णानामेव तत्र बोधः भवति। वर्णानां भिन्नक्रमेण तत्र उपस्थापनं भवति। अतः क्रमेण न भवति। तत्र मातृकापाठे आ इ उ एवं पठामः। अत्र आ इ उ ऋ लृ इत्येवं क्रमेण भिन्नक्रमेण अत्र वर्णाः स्थापिताः सन्ति। तथैव तत्र अन्ते व्यञ्जनवर्णाः अपि तत्र भवन्ति। नकारः, ककारः, नकारः, चकारः, टकारः, नकारः इत्यादि। तदपि वयं ज्ञातवन्तः। तत्र विशेषः तत्र नकारद्वयमस्ति, पुनः हकारद्वयमस्ति इति वयं ज्ञातवन्तः। अत्र मातृकापाठे पुनः अ आ इ ई एवम् अकारस्य एव द्विप्रकाररूपमपि तत्र भवति। यथा अकारः आकारः द्वयमपि तत्र भवति। अत्र अ इत्येव भवति। अत्र यद्यपि आ इति भवति, परन्तु अत्र अकारस्य सर्वे भेदाः तत्र गृह्यन्ते इति स्मर्तव्यम्। यद्यपि अत्र अकारः एकः एव दृश्यते, तथापि अत्र कालभेदेन तत्र अकारस्य रूपत्रयं भवति। अकारः आकारः पुनः प्लुताकारः एवं रूपत्रयं भवति। तत्र कालभेदेन पुनः नासिकात्वभेदेन पुनः स्वरभेदेन च अकारस्य 18 भेदाः भवन्ति इति ज्ञातव्यम्। अग्रे वयं प्रथमप्रकरणे वयं कथं तत्र अकारस्य 18 भेदाः भवन्ति इति वयम् अग्रे ज्ञास्यामः। इदानीम् अकारः इति चेत् तत्र सर्वे अकाराः तत्र गृह्यन्ते। अकारः आकारः पुनः अकारस्य सर्वे भेदाः तत्र गृह्यन्ते इति ज्ञातव्यं। पुनः इकारस्य एव तद्वदेव तद्वयं दृष्टवन्तः। पुनः विसर्गः अत्र न भवति, अनुस्वारः अपि न भवति। पुनः जिह्वामूलीयः, अनन्तरम् उपध्मानीयः, एते वर्णाः तत्र न भवन्ति इत्यपि वयं दृष्टवन्तः। अस्तु, अग्रे चरामः। तत्र प्रथमं प्रकरणं पश्यामः चेत् तत्र 13 सूत्राणि संज्ञासूत्राणि भवन्ति। अनन्तरम् एकं विधिसूत्रं भवति। अत्र हलन्त्यम्, अदर्शनं लोपः, आदिरन्त्येन सहेत इत्येवं वयं गतकक्षायां पठितवन्तः। पुनः एकमेव तत्र विधिसूत्रं भवति, तस्य लोपः इति। अद्यतनपाठं प्रति गच्छामः। अद्य साक्षात् सूत्रपठनमेव भवति, परन्तु सूत्रपठनात् प्राक् अस्माभिः किञ्चित् ज्ञातव्यं भवति। तत् ज्ञात्वा वयम् अग्रे चरामः। कः विषयः इति चेत् इत्संज्ञा नो चेत् इत्संज्ञा कार्याणि इति किञ्चित् ज्ञात्वा सूत्रं पठामः। तत्र इत् इति काचित् संज्ञा भवति। पुनः संज्ञायाः किञ्चन प्रयोजनमपि भवति। तत् किम् इति वयं ज्ञास्यामः। अत्र प्रायशः भवन्तः दृष्टवन्तः, प्रायशः यदा वयम् आरम्भकाले वयं संस्कृत अध्ययनं कृतवन्तः प्रवेश इत्यत्र, तत्र प्रत्ययः इति शब्दः श्रुतः एव। अत्र तवतु इति प्रत्ययः, तुमुन् इति प्रत्ययः, एवं प्रत्ययशब्दं श्रुतवन्तः एव। तत्र कदाचित् न सर्वदा प्रायशः प्रत्यये केचन वर्णाः दृश्यन्ते, परन्तु अन्तिमं रूपं पश्यामः चेत् तत्र
तानि रूपाणि नो चेत् ते वर्णाः न भवन्ति। उदाहरणं पश्यामः चेत् लेप् इति प्रत्ययः वर्तते। लेप् प्रत्यय रूपं भवति प्रायशः प्रकृत्य नो चेत् स्वीकृत्य विलिख्य इत्यत्र पश्यामः चेत् यत्र विलिख्य इति पदं भवति तत्र यकारः एव श्रूयते, परन्तु प्रत्ययः तु लेप् इति प्रत्ययः भवति। तत्र लकारः अपि भवति पकारः अपि भवति, परन्तु यदा तेन प्रत्ययेन किमपि पदं निर्मीयते पदे तु केवलं यकारः एव श्रूयते। एतत् बहुवारम् अस्माभिः दृष्टं। तथैव तवतु प्रत्ययं स्वीकुर्मः चेत् तत्रापि आरम्भे विद्यमानः ककारः तथैव अन्ते विद्यमानः उकारः उभयोः अपि श्रवणं न भवति अन्ते। अत्र तवतु इत्यत्र तवत् इत्येव श्रूयते, ककारः वा उकारः वा न श्रूयेत। तथैव अन्येषां प्रत्ययानां तद्वदेव वयं दृष्टवन्तः खलु। तत्र किमर्थं लकारः न दृश्यते, किमर्थं पकारः न दृश्यते इति चेत् तत्र किञ्चित् कार्यं प्रचलति व्याकरणशास्त्रे। यदा लेप् इति प्रत्ययं स्वीकृत्य पदनिर्माणं कुर्मः तदानीं किञ्चित् कार्यं वयं कृत्वा तदनन्तरं तत्र योजनं भवति। तत्र प्रथमं कार्यं सर्वदा सामान्यतया सर्वासु प्रक्रियासु अपि प्रथमं कार्यं भवति इत् कार्यम् इति उच्यते। इत् कार्यम् इति चेत् एतादृशानाम् अत्र ये वर्णाः अन्तिमरूपे न दृश्यन्ते तेषाम् अपसरणं, तेषां निष्कासनं, निरसनम् एव इत् कार्यम् इति नाम्ना ज्ञायते। तद् अस्माभिः स्मर्तव्यं। प्रथमं कार्यं सामान्यतया एतदेव भवति। यदि प्रत्ययं स्वीकुर्मः प्रत्यये विद्यमानानाम् अनावश्यकवर्णानां निष्कासनं कृत्वा मूलं प्रत्ययं स्वीकृत्य तस्य कार्यं वयं कुर्मः। अस्तु, एतद् इत्कार्यम् इति उच्यते। अत्र किमर्थम् एतादृशं क्रियते इति चेत् तत्र केनचित् आचार्येण श्रावितम् एतद्। उदाहरणं वयं दूरवाणीं क्रेष्यामः इति चिन्तयन्तु। इदानीम् आपणात् दूरवाणीं वयं क्रेष्यामः, केवलं दूरवाणी एव दीयते वा? न, दूरवाण्या सह तत्र अन्यानि वस्तूनि अपि तत्र पेटिकायां स्थापयित्वा पेटिकारूपेण भवति। पेटिकाम् उद्घाट्य पश्यामः चेत् तत्र दूरवाणी अपि भवति, पुनः चार्जिङ्ग् केबल्, वारण्टी कार्ड् इत्यादि सर्वं तत्र भवति एव। अत्र दूरवाण्याः एव क्रयणम् अस्माभिः क्रियते, तथापि अन्यानि वस्तूनि अपि तत्र आगच्छन्ति। किमर्थं भवन्ति इति चेत् तत्र अस्तु एतद् अधिकम् अस्ति, तत्र स्थापयित्वा प्रेष्यामः इति न प्रेषितानि तानि वस्तूनि खलु। तत्र तेषां वस्तूनां किञ्चित् प्रयोजनं भवति। उदाहरणं, यदि दूरवाण्याः चार्जिङ्ग् कर्तुम् इच्छामः तदानीं चार्जिङ्ग् केबल् इत्यस्य आवश्यकता भवति। पुनः यदि दूरवाण्याः समस्या काचित् भवति तदानीं वारण्टी कार्ड् स्वीकृत्य तस्य प्रयोगं कुर्मः। यदाचित् वैयक्तिकरीत्या वयं श्रोतुम् इच्छामः हेड्फोन्स् इति प्रयुज्मः। तद्वदेव सर्वाणि वस्तूनि पेटिकायां सन्ति, परन्तु सर्वदा तेषां प्रयोगः न भवति। प्रयोगस्तु दूरवाण्याः एव भवति। अन्येषां वस्तूनां तत्र साहाय्यं तत्र भवति इति वयं जानीमः। तद्वदेव यद्यत् पाणिनिः वक्तुम् इच्छति, इदानीं प्रत्ययः अस्ति लेप् इति प्रत्ययः, तत्र यकारः एव इष्टः। तत्र प्रकृत्य विलिख्य इत्यत्र सर्वत्रापि यकारः एव इष्टः। तथापि पाणिनिः यदा तस्य पैकेजिङ्ग् करोति तदानीं लकारस्य अपि योजनं करोति, पकारस्य अपि तत्र योजनं करोति। किमर्थम् इत्युक्ते यदा लेप् प्रत्यय योजनं कुर्मः तदानीं कीदृशं व्याकरणं कार्यं भवति इति ज्ञापयितुं तत्र एते वर्णाः योजिताः भवन्ति। अत्र लकारः किमर्थं, पकारः इति किमर्थम्? उदाहरणं लेप् इत्यत्र पकारः अस्ति, किमर्थं तत्र पकारः योजितः? यद्यपि न श्रूयते अन्ते, किमर्थं तत्र योजितः इति चेत् पकारेण एव तत्र प्रकृत्य इति रूपं स्वीकुर्मः चेत् तत्र प्रकृत्य स्वीकृत्य इत्यत्र कृत्य इत्यत्र कृ इति धातुः भवति, या इति लेप् प्रत्ययात् यकारः भवति, मध्ये तकारः अस्ति। प्रकृत्य अनन्तरं स्वीकृत्य तत्र तकारः मध्ये श्रूयते। सः तकारः अत्र पकारः अस्ति इति कारणेन तत्र तकारः आगच्छति इति ज्ञातव्यम्। अतः पाणिनिः किं करोति, अत्र पकारं योजयति, योजयित्वा
अत्र प्रकृत्य अत्र कृ धातोः तत्र मध्ये तकारः भवति इति तत्र पकारेण सह ज्ञापयति तन्निमित्तमेव अत्र पकारः भवति तद्वतेव तत्र लकारः अपि लकारस्य स्वरविशेष कार्यं किञ्चित् अस्ति इदानीं वयं न पश्यामः तत्र लेप् इत्यत्र लकारस्य स्वरविशेष कार्यं भवति पकारस्य तादृश तकारः अन्तिमरूपे केषुचित् रूपेषु अन्ते तकारः भवति इति कारणेन तत्र पकारः योजितः तद्वतेव सर्वत्र पाणिनिना यद्यत् प्रोक्तम् उदाहरणं प्रत्ययः वा भवतु धातुः वा भवतु सर्वत्र अपि एतादृश वर्णान् सह योजयित्वा एव उपदिशति अतः तत्र अनर्थकं योजितम् इति तथा न स्वीकरणीयं तस्य अर्थः भवति व्याकरणकार्यं यदा कुर्मः तदानीं तत्र अर्थः अस्ति इति ज्ञातव्यम् तत्र इत्कार्यम् इति चेत् तादृशानां येषां वर्णानाम् अन्ते उच्चारणं न भवति अन्ते तस्य रूप उपस्थितिः न भवति तेषां वर्णानां निष्कासनमेव इत्कार्यम् इति ज्ञायते अतः अत्र लेप् इति स्वीकुर्मः चेत् लकारस्य निष्कासनं पुनः पकारस्य निष्कासनं कृत्वा केवलं यकारमेव स्वीकृत्य कार्यं कुर्मः तादृश लोपकरणमेव इत्कार्यम् इति व्यवहारः भवति इदानीं तत्र इत्कार्ये सोपानद्वयं भवति एतत् सम्यक् ज्ञातव्यं तत्र इत्कार्ये सोपानद्वयं भवति प्रथमं सोपानं भवति अत्र लेप् इति प्रत्यये के वर्णाः अन्ते न श्रूयन्ते अथवा केषां वर्णानां निष्कासनं करणीयम् इति आविष्करणम् एव तत्र प्रथमं सोपानम् अत्र लकारस्य पकारस्य लोपः भवति इति ज्ञानम् एव तत्र प्रथमं सोपानं द्वितीयं सोपानं तु तेषां निष्कासनम् इति द्वितीयं सोपानं so there are two steps first step is to identify the letters which are going to be removed and the second step is to remove those letters okay so अत्र पश्यामः चेत् तद्वतेव दुःखिणी इति धातुः अत्र करोति इति रूपं तत्र डु इति पुनः ञ इति द्वयोः अपि निष्कासनं भविष्यति पुनः अन्ते कृ इत्येव अवशिष्यते अतः एव कृतवान् कृतं कृत्य एवं रूपाणि तत्र सिद्ध्यन्ति अतः अत्र प्रथमं पश्यामः चेत् येषां वर्णानां एतादृशं वयं ये वर्णाः अस्माभिः चिताः भवन्ति ते वर्णाः इत् संज्ञकवर्णाः इति ज्ञायते उदाहरणं तेषां नाम भवति इत् इति so the one letters which are identified to be removed later they are called as it so it iti sanya bhavati sa sanya yesham varnanam lopah param bhavati tesham varnanam athva tesham varna samudayanam it iti sanya bhavati atah atra lep ityatra pashyamah chet lakarasya it sanya bhavati pakarasya it iti sanya bhavati dukhini ityatra du ityasya it iti sanya bhavati ञकारस्य पुनः इत् इति संज्ञा भवति अत्र डु इत्यत्र वर्णद्वयं वर्तते डकारः उकारः द्वयोः मिलित्वा अत्र डु इति वर्णसमुदायस्य इत् इति संज्ञा भवति अतः प्रथमं सोपानं भवति इत् संज्ञाकरणम् इति प्रथमं सोपानं द्वितीयं सोपानं इत् वर्णानां निष्कासनम् अथवा लोपः इति द्वितीयं सोपानं तद्वदेव अग्रे पश्यामः अट् इति आगमः तत्र टकारः इत् संज्ञकः भवति पुनः तवतु इति प्रत्ययः तत्र अस्तु तुमुन् इति प्रत्ययः तत्र नकारः इत् संज्ञकः भवति पुनः तवतु इत्यत्र ककारः इत् संज्ञकः पुनः तिप् इत्यत्र पकारः इत् संज्ञकः पुनः तवतु इत्यत्र उकारः अपि इत् संज्ञकः भवति इदानीं द्वितीयं सोपानं किं भवति अत्र अट् इत्यत्र अत्र इत् संज्ञकवर्णानां लोपः एव द्वितीयं सोपानं भवति अतः तेषां निष्कासनं कृत्वा अट् इत्यत्र आ इति तिष्ठति पुनः तवति इत्यत्र तवत् इति तिष्ठति अतः एव पठितवत् इति प्रातिपदिकं भवति पुनः पठितवान् इति प्रथमा एकवचनरूपं भवति पुनः तिप् इत्यत्र ति इत्येव अवशिष्यते पठति तत्र ति इत्येव भवति पठतिप् इति न वदामः
पुनः तुमुन् इत्यत्र तुम् इत्येव अवशिष्यते, अतः पठितुम् इति भवति। किमर्थम् इत्युक्ते तेषाम् इत्संज्ञा भवति, इत्संज्ञया तेषां लोपः अपि भवति इति ज्ञातव्यम्। अतः कार्यद्वयं भवति इति ज्ञातम्। अत्र इतोपि एकं ज्ञातव्यं, यद् येषां वर्णानां लोपः भवति तेषां सर्वेषामपि इत्संज्ञा भवति इति न। उदाहरणं तुमुन् इत्यत्र उकारस्य इत्संज्ञा न भवति, परन्तु उकारस्तु न श्रूयते अन्ते। किमर्थम् इति चेत् अयम् उकारः उच्चारणार्थः इति उच्यते। So this is added to ease the pronunciation of this pratyaya. So तुमुन् इत्यनेन अत्र यदि उकारः न भवति चेत् कथं वयम् उच्चारयामः? तुमुन् अत्र उच्चारणं सम्यक् न भवति प्रथमं, द्वितीयं तस्य रूपस्य रक्षणं न भवति। उदाहरणं तुमुन् इत्यत्र उकारः न भवति चेत् तदानीं निश्चयेन तत्र सन्धिः भवति। सन्धिः भवति चेत् किञ्चित् अनिष्टं रूपं तत्र भवेत्। तद् मा भवतु इति आशयेन तत्र उकारः भवतु। उकारस्य प्रयोजनद्वयं भवति। एकं तु रूपरक्षणम् इति एकं, द्वितीयं सरलम् उच्चारणं भवति इति द्वितीयं प्रयोजनं। सो यथा वयं दूरवाणी क्रेष्यामः तदानीं तत्र थर्मोकोल् इति भवति। थर्मोकोल् इत्यस्य कार्यं किं? दूरवाण्याः रक्षणं। तद्वदेव अत्र उकारस्य कार्यं तुमुन् इति प्रत्ययस्य रक्षणं। तथैव तुमुन् प्रत्यय उच्चारणे क्लेशाभावः इति प्रयोजनद्वयं तत्र भवति। अतः उकारस्य इत्संज्ञा न भवति। अतः यद्यपि इत्संज्ञा न भवति, पुनः तद् उच्चारणार्थम् इति स्वीकृत्य तस्य अपि वयं निष्कासनं कुर्मः। परन्तु तस्य निष्कासनं तु अत्र इत्कार्यम् इति न उच्यते। एतत् सम्यक् स्मर्तव्यम्। अतः सोपानद्वयम्, इत्संज्ञाकरणम् इति प्रथमं सोपानम्, अनन्तरं लोपकरणम् इति द्वितीयं सोपानम्। अत्र इत्संज्ञाकरणे कानिचन सूत्राणि भवन्ति। तत्र 7 सूत्राणि भवन्ति। उपदेशे अजानुनासिके इत्यतः 7 सूत्राणि तत्र भवन्ति। उपदेशे अजानुनासिके इत् हलन्त्यम् अनन्तरं कानिचन सूत्राणि नाव्यभक्तौ तु स्मः इत्येवम्। तद्वत् एव लोपकरणे एकमेव सूत्रं भवति, तस्य लोपः इति एकं सूत्रम्। अत्र किं भवति? प्रथमसोपाने 7 सूत्राणि भवन्ति। किमर्थं? के वर्णाः तत्र इत्संज्ञकाः भवन्ति इति सूचयितुं 7 सूत्राणि तत्र भवन्ति। यदि इत्संज्ञा दत्ता भवति, यदि इत्संज्ञकाः वर्णाः चिताः भवन्ति, तदानीं तत्र एकमेव सूत्रं पर्याप्तं तेषां सर्वेषां लोपं कर्तुम्। अतः एकमेव तत्र सूत्रं भवति, तस्य लोपः इति। अत्र पुनः पश्यामश्चेत् सो टोटल् कति सूत्राणि? अत्र 7 सूत्राणि प्लस् तस्य लोपः इति एकं सूत्रम्, 8 सूत्राणि। पुनः तत्र तस्य लोपः, यद्यपि लोपशब्दस्य ज्ञानं भवति लौकिकप्रयोगे अपि, तथैव तत्र लोप इति व्याकरणशास्त्रे संज्ञा भवति सः अपि। तर्हि यदि लोप इति संज्ञा भवति तर्हि तत्र संज्ञासूत्रं किञ्चित् भवति एव। तत्र किं सूत्रं वर्तते इति चेत् तदानीम् अदर्शनं लोपः इति अपरं सूत्रं भवति। स अदर्शनं लोपः इति संज्ञासूत्रं, तेन लोपसंज्ञा विधीयते। अतः एव तस्य लोपः इत्यत्र लोपशब्दस्य कः अर्थः इति ज्ञातुं शक्नुमः। अतः तस्य लोपः इत्यनेन इत्संज्ञकावर्णानां लोपः क्रियते। अतः तस्य लोपः इति विधिसूत्रम्। अतः अदर्शनं लोपः इति संज्ञासूत्रं, तस्य लोपः इति विधिसूत्रं। पुनः अत्र इत्संज्ञाकरणे यानि सूत्राणि तत्र 7 सूत्राणि भवन्ति, तानि अपि संज्ञासूत्राणि भवन्ति। किमर्थम्? अत्र इत् इति संज्ञा दीयते। अतः अत्र उपदेशे अजानुनासिके इत् वा भवतु, हलन्त्यं वा भवतु, नाविभक्तौ तु स्माः वा भवति, अत्र यत् किमपि सूत्रं भवतु, तस्य कार्यं निष्कासनं नास्ति। तस्य कार्यं केवलम् इत्संज्ञा विधानमेव तस्य कार्यम्। तस्य लोपः इत्यनेन एव तादृशानां वर्णानां लोपः भवति इति ज्ञातव्यम्। So let's quickly have quick Q&A. Any questions so far? महोदय, अत्र इत्संज्ञा प्रकरणम् अत्र अधः सूत्राणि सन्ति किल, उपदेशाजुनासिक इति कानिचन सूत्राणि सन्ति, तेषां लोपः भवति वा इति, तस्य लोपः इति अन्ते भवति,
इत्युक्ते यानि सूत्राणि तस्मात् सूत्रात् पूर्वं भवति तेषां सर्वेषां लोपः भवति वा? आमाम्. सो वी हैव 7 सूत्रम्स्. तत्र 7 सूत्रैः इत्संज्ञकवर्णानाम् आविष्करणं भवति. दट्स् इट्. वी जस्ट आइडेंटिफाई इत्संज्ञावर्णास् and tasya lopah iti ekeneva sutrena tesham sarvesham lopah bhavati. Is that clear? Tasya ityukte no, that we will see later. We will not go with the pada artham anantaram vayam pashyamah. Yeah. Dhanyavadah. Astu. Hari Om Mohoday. Hari Om. Mohoday adarshanam lopa punah vadatu. आदर्शनं लोपः इति संज्ञासूत्रं तत्र लोपसंज्ञा विधानं तत्र भवति. अत्र तस्य लोपः इत्यत्र लोप इत्यस्य कः अर्थः? तत्र आदर्शनं लोपः इति अपरं सूत्रं भवति. So don't worry. So we are going to read each one of them in detail in the later. But this is just an introduction of the overall it karyam. Hari Om. Namaste Mahodaya. Namaste. महोदय तत्र इदानीं वयम् उपदेशे अजनुनासिक इति उपयोगं कृतवन्तः वा? यदा उदाहरणमस्ति ल्यप् डुकृन् इक्तौतु तत्र इक्तौतु मध्ये उकारं न अत्र उपदेशे अजनुनासिक इति एकमेव सूत्रं नास्ति. तत्र 7 सूत्राणि भवन्ति. इदानीं नास्ति किल? अतएव एकं द्वय स्थानद्वये उकारः अस्ति. अतः एव किञ्चित् संशयः. न अत्र ल्यप् इत्यत्र लकारः लशक् वदति इति सूत्रेण तत्र लकारस्य इत्संज्ञा भवति. एवं तत्र भिन्न सूत्राणि तत्र भवन्ति. No, I didn't get the question. I think I missed it. What was the question? द्वयं तत्र दृष्टमस्ति. उपदेशे तदन्त हलन्त्यम्. उपदेशे इदानीं तत्र एक्साम्पल् उदाहरणं न अत्र कस्य सूत्रस्य किं कार्यम् इति वयं न पश्यामः. अत्र 7 सूत्राणि भवन्ति. तैः सूत्रैः अत्र संज्ञा भवति. तदेव इदानीं ज्ञातव्यम्. अस्तु महोदय, धन्यवादः. अस्तु. Namaste Mahoday. नमस्ते. You used the word nishkasanam. What is the meaning? लोपः भवति. तस्य दर्शनं न भवति इति अर्थः. Another question I have. You said about Sapta Sutrani. What are the others? You have only given 2 under Itsanya. What are the other 5 Sutrani there? तानि सूत्राणि अत्र पाठ्यक्रमे नासन्ति. अत्र उपदेशे अजनुनासिक इति हलन्त्यं तस्य लोपः आदर्शनं लोपः चतुर्णामेव अध्ययनम् अत्र अस्मिन् प्रकरणे भवति. अस्मिन् प्रकरणे नाम अस्मिन् वर्गे. So we have 7 sutras, but other sutras we will study in the later parts of Laghu Siddhanta Kaumudi. But in the first 4 chapters we have only 4 sutras. Astu. Dhanyavadah. Astu. महोदय संज्ञायाः 7 प्रकरणानि सन्ति इति दृष्टवन्तः. 7 सूत्राणि इत्युक्ते 7 तस्य 7 मार्गाः वा? इत्संज्ञायाः 7 न तत्र 7 सूत्राणि भवन्ति. इत्संज्ञा विधायकानि भवन्ति. उदाहरणम् उपदेशे हलन्त्यम् इत्यनेन अन्तिम हल् वर्णानाम् इत्संज्ञा भवति. पकारः टकारः नकारः पकारः ञकारः तेषाम् इत्संज्ञा भवति. पुनः उपदेशे अजनुनासिक इत् इत्यनेन तत्र टौत् इत्यत्र उकारस्य इत्संज्ञा भवति. एवं 7 सूत्राणि पृथक् आगत्य तेषां स्वयं कार्यं कृत्वा केषाम् इत्संज्ञा भवति इति सूचयन्ति. They are different forms of Itsamya, different ways Itsamya can be understood. That is the 7 sutras. There are 7 rules to identify the Itsangya, you can say that way. Yeah, 7 rules. And for all of them, Lopakaranam is a common thing, common action plan. Common action to remove all of them, yes. एवं महोदय लोपकरणम् इत्युक्ते लोपः इत्संज्ञा the last letter gets lopa, you remove it, right? Yeah, deletion is lopa, yes. Then adarshanam lopah ityukte kim? So lopah iti sanya bhavati shastre. So it's not just a word we use in the laukika prayoga. It's lopa is a sanya. So if it is a sanya, we need a sanya sutram to explain what is lopa. So that is adarshanam lopa. Not clear mahodaya. No, tasya lopah iti uktam. तत्र लोपः इत्यस्य कः अर्थः इति चेत् तत्र लौकिक अर्थः नास्ति. लोपः इति शास्त्रीयसंज्ञा भवति इति अर्थः.
तर्हि शास्त्रीयसंज्ञा इत्युक्ते वृद्धिः इत् गुणः एताः संज्ञाः शास्त्रीयसंज्ञाः भवन्ति. यदि शास्त्रीयसंज्ञाः भवन्ति तासां पुनः विधिसूत्राणि क्षम्यतां संज्ञासूत्राणि भवन्ति. सो तर्हि लोप इत्यस्य संज्ञासूत्रमेव आदर्शनं लोपः इति उच्यते. ओके, अस्तु महोदय. तवतु प्रत्यये उकारः उच्चारणमात्रमेव अस्ति. कुत्र उकारः? तुमुन् इत्यत्र उकारः तवतु प्रत्यये तुमन् प्रत्यये अपि उकारः उच्चारणमात्रमेव अस्ति. न न न तवतु प्रत्यये उकारस्य कार्यं भवति. अतः एव तत्र कृतवन्तः तत्र नकारः भवति. कृतवन्तः इति बहुवचनरूपे तत्र नकारः उकारेणेव तत्र भवति. तत्र उच्चारणार्थं नास्ति, परन्तु तुमुन् इत्यत्र उच्चारणार्थं वर्तते उकारः. So that's why I picked this example. The same ukara, some places it is a itsanya because it has some special karyam, and in other places it is just a uchcharanartha. अत्र सप्त नियमाः सन्ति खलु अत्र इत्संज्ञाकरणमध्ये. अत्र किमपि एकनियमः परिपालयति चेत् अत्र इत्संज्ञा भवति. एतदेव वा स्पष्टम्? सप्त नियमाः, there are different rules. Each one will identify different itsanya varnas. Once they are identified, will be removed later. Yeah, need not be applied. For example, atti ityatra halantyam iti ekam sutram tatra pravartate. पुनः तवति इत्यत्र सूत्रद्वयं प्रवर्तते. तथा अन्य प्रश्नः अत्र ञमुडागमसन्धिमध्ये अत्र उकारः अस्ति खलु तदपि उच्चारणार्थम् एव भवति वा? तद् वयं तत्र वयं सन्धिप्रकरणे वयं तत् सूत्रमपि वयं पठामः. ञमुडावगमः कुत्र भवति, कथं भवति, तदानीं ज्ञास्यामः. अहं पठितवती उकारः उच्चारणार्थम् एव भवति इति अहं पठितवती. तथा नास्ति. तत्र प्रत्ययं दृष्ट्वा एव वक्तव्यं. तत्र तवति इत्यत्र उकारस्य उच्चारणत्वं नास्ति, उच्चारणार्थं नास्ति, तत्र कार्यं भवति किञ्चित्. अस्तु महोदय, धन्यवादः. हरि ओम्. नमस्कारः. एतानि सप्तसूत्राणि अस्य पाठ्यक्रमे नास्ति चेदपि अस्माकं ज्ञानार्थं एतानि सूत्राणि प्रदर्शयितुं शक्नोति वा? आम्, शक्यते, परन्तु इदानीं प्रायशः अग्रिमकक्षायां लघु परिचयं प्राप्नुमः तत्र, यदि इच्छन्ति चेत्. नमस्ते महोदय, हर्ष अस्मि. नमस्ते. I have a question regarding the pratyaya, lit pratyaya, and all the other words that we have in that box, lapya, at, tumun, etc. And we know that the one which is in a red box that you said they are going to be disappear. Yes. So only the year is left. So what is the varna that is disappeared? They are called itsanya. So what is remaining? What are they called? तत् दृश्यरूपम् इति उच्यते. सो दृश्यरूपं अत्र लेप् इति उपदेशरूपं लेप् इति भवति. दृश्यरूपं या इति भवति. अत्र अट् इत्यस्य दृश्यरूपम् आ, तुमुन् इत्यस्य दृश्यरूपं तुम्, तिप् इत्यस्य दृश्यरूपं ति. अवगम्यते वा? Okay. So then we just consider, are we supposed to consider only that varna here when we see the lapya rupa? Yes. So we just add ya to the dhatus, but we use la and pa for some other karyams when you add yakara. Here, Angila Bhashayam letter silent bhavati nava, K-N-O-W, no. Tatha सैलेंट इत्युक्ते तत्र लेखनसमये सः वर्णः भवति, परन्तु तस्य उच्चारणं न भवति सैलेंट लेटर्स् इत्यस्य. परन्तु अत्र तथा नास्ति, लेखनमपि न भवति. आमाम्. उदाहरणं प्रकृत्य इत्यत्र लकारः एव वयं न लिखामः, लकारं न लिखामः, पकारं न लिखामः. So we cannot say they are silent letters. Itsanya, only 6 pratyaya will come. Only all these 6. Left, No, these are just examples. We have many such examples. We'll see that later, but these are just examples. I have taken 6 examples, but you have many such. Yeah. It is only for this krudanta pada. No, even for dhatu. Dukni is a dhatu, and tip is a thing pratyaya,
and tumanisa kridanta. Yeah, everything. Not just, there's no limitation. So where exactly we should apply this rule? Okay, that we'll see later. But in general, if you want to know which are getting each sanyas, you have to refer to the Vyakyas or you have to listen to your gurus. But we have rules. We'll study that later. What is the meaning of it here? Okay, there is no meaning of it. It is just a sanya. It's not like a vridhya or guna. It doesn't have any laukika meaning. It is only the shastriya sanya. So it just says wherever I call it, then because of tasya lopa sutra, they all get vanished. That's what Panini says. And this is, remember, this is just Paninina kalpita sanya. Tatheva Paninina kalpitam karyam. So this is not something which is done in the Sanskrit language. When Panini made his grammar, he used these letters to identify certain Vyakarana karyams. Then he himself removes by tasya lopaha as another sutram, he removes them. So basically at the end you will still hear it as a prakritya, viklikhya and all. But these are all made by Panini. And it's not the language specific, it is Panini specific and Vyakarana specific terms. This is the second one that under Lopa Karanam, the first column, the third word Tumun, the two boxes are there. One is grey and one is pink color. What is the difference? The pink is the Itsanya Lopam, but the grey is not because of Itsanya, because it is just Uchcharanartham. The Ukara is here, that is for Uchcharanartham. Okay, that's for Uchcharanam. So, for Uchcharanam or for any other thing other than Lopa, you will show it differently. It could be anything other than Uchcharanam also? Yeah, there are another example, some other. Mostly Uchcharanartham is seen actually, but others, mostly Uchcharanartham we can see there. But they are not disappear because of tasya lopa. Remember that. That's important. Only the red boxes are because of tasya lopa. That pink one I understood. That grey one in between, what is the reason? Yeah, that is Uchcharanartham tesham lopaha bhavati. So it won't appear. Okay. It won't appear. Then the second column, that under that Iktvatu, that you said it is other than Uchcharanam, no? Yeah. So if there are more than one function, how to differentiate? How will we know what it is? So that we will know when we are studying that specific sutram. We will read the Vyakyas and understand why it is. There will be many reasons, is it, other than yes. Uchcharanam? Yes. So here, lep ityatra pakarasya punaha tip ityatra pakarasya ubayoho pakarayoho api binnam karyam bhavati. Samanameva karyam nasti. Punaha ukaraha atra ukaraha uchcharanarthaha atra ukaraha tatra karyam bhavati binnam karyam. So all these things we will know only when we. Kim karyam we will know later. Yeah, kim karyam tad vayam sutra patana velayam yasyamaha. Astu, we'll quickly move. Astu Mahoday. Yeah, astu. Dhanyavadah. Astu, dhanyavadah. Vayam agrima kakshayam milishyamaha.